वंदे संस्कृतमातरम् स्वस्ति श्री शुभकृत्नाम संवत्सरस्य भाद्रपद बहुल एकादश्याः बुधवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य सेप्टेम्बर् विंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साई सरस्वती, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। लिथुवेनिया देशस्य अलेक्जेंडर सोरोकिन नाम धावन क्रीडाकारः यूरोपियन चैंपियनशिप क्रीडा स्पर्धासु ह्यः चतुर्विंशति घंटासु 19,300 लव षट् किलोमीटर्स धावित्वा प्रपंचे एव विशेष ख्यातिं प्राप्तवान्। एयर एशिया प्रमुख विमान यान संस्था राष्ट्रीय प्रयाणेषु अंतरराष्ट्रीय प्रयाणेषु च 50,00,000 विमान चीटिकाः स्वस्य 21तम जन्मदिवसस्य अवसरे निःशुल्क रूपेण प्रदातुं ह्यः निर्णयं स्वीकृतवती। एतदर्थं यात्रिकाः अस्य मासस्य 25तम दिनांकात् पूर्वं आरक्षणं कुर्वन्ति चेत् ते आगामि 23-2000तम वर्षस्य जनवरी प्रथम दिनांकात् अक्टोबर मासस्य 28तम दिनांकयोः मध्ये प्रयाणं कर्तुं शक्ष्यन्ति इति। उत्तर प्रदेशस्य अयोध्यायां श्री रामचंद्रस्य 150-200 मीटर्स उन्नत विग्रहः प्रमुख शिल्पिना राम वी सुतार महोदयेन विनिर्मीयते। एतस्य निर्माणानन्तरं एषः विग्रहः प्रपंचे एव विशिष्टा भविष्यति इति। महाराष्ट्र राज्यस्य गांधीनगरस्य कविता चावला नामनी एका सामान्या गृहिणी ह्यः कौन बनेगा करोड़पति प्रश्नमंच कार्यक्रमे सर्व प्रश्नानां समाधानं दत्त्वा एक कोटि रूप्यकाणि जितवती। आंध्र प्रदेशस्य तिरुमल क्षेत्रे अधुना श्री श्रीनिवासस्य दर्शनार्थं 12 घंटाः भवन्ति। भक्ताः 12 महाप्रकोष्ठेषु अधुना प्रतीक्षमानाः सन्ति। ह्यः एकस्मिन् दिने एव 67,000 भक्ताः स्वामिनः दर्शनं कृतवन्तः। 31,000 भक्ताः स्वीय शिरोजान् स्वामिने समर्पितवन्तः इति। तेलंगाणायाः संस्कृतभारती नल्गोंडा नगरे अन्तर्जाल माध्यमेन संस्कृत संभाषण वर्गं संचालयति। विभाग संयोजकस्य आचार्य शिव महोदयस्य शिक्षणे प्रायः 70 जनाः छात्र रूपेण भागं गृहीत्वा उत्तमतया संस्कृताध्ययनं कुर्वन्तः सन्ति इति वार्ताः। अद्यतनं सुभाषितम्। आयुषः क्षणये कोऽपि सर्वरत्नैर्न लभ्यते, नीयते तद्वृथा येन प्रमादः सुमहानहो। भावः, सर्वरत्नानि दत्त्वा अपि जीवनस्य एकक्षणमपि पुनः प्रत्यानेतुं न शक्यते। ये स्वजीवनं व्यर्थं कुर्वन्तः भवन्ति ते भविष्ये महतीं समस्याम् अवश्यम् अनुभविष्यन्ति इति।